अधुना सर्वता पूर्वम अहम अस्याम काव्य गोष्ठ्याम आह्वये इंद्र वज्रा छंदसा सुंदरम डॉक्टर डॉक्टर बलराम शुक्ल महोदय इंद्र वज्रा छंदसा अहम आह्वये स्वाध्याय शील शिमलाधिवासी ज्ञानार्जनाय भ्रमणोत्सुकश्च स्वाध्याय शील शिमलाधिवासी ज्ञानार्जनाय भ्रमणोत्सुकश्च ई काव्य गोष्ठ्यां पठनाय काव्यम संप्रार्थ्यते श्री बलराम शुक्लः संप्रार्थ्यते श्री बलराम शुक्लः अधुना श्रीमद् बलराम शुक्ल महोदय विदुषः कवीन् यथा यथं प्रणमामि पुरस्सरं या दुग्धेव कविदोग्ध्रिभिरन्वहं हृदिनः सन्निधत्तां सा सूक्तिधेनुः सरस्वती अपि मम ध्वनिः श्रूयते आम् श्रूयते श्रूयते खलु आम् आम् सर्वं श्रूयते अस्यां कविसंगोष्ठ्यां समुपस्थितानां सर्वेषामपि प्रवयसां कवीनां विदुषां चरणयोः प्रणिपातपुरस्सरं ये प्रमुखाः अत्र विद्वांसः विद्यन्ते सेमवाल् महोदयाः अस्माकं प्रेरणास्पदं शुक्लमहोदयाः अस्माकं गुरुकर्ताः श्रीमन्तः मधुरमहोदयाः अस्य अकादम्याः उपाध्यक्षवर्याः अस्माकं गुरुभूताः भाटियामहोदयाः सर्वस्यापि अस्य प्रकल्पस्य जीवातुभूतः डाक्टर् जीतराम भट्टमहोदयः सर्वेषामपि पुनः पुनः प्रणम्य अथ च ये अस्माकं प्रत्यक्षतया अप्रत्यक्षतया च यावन्तोऽपि श्रोतारः द्रष्टारः विद्यन्ते रसिकाः सामाजिकाः सर्वानपि अस्मिन् विशिष्टे ई संस्कृतकाव्यगोष्ठी प्रसंगे अभिनन्दनं कृत्वा अहं स्वकीयं काव्यं प्रस्तौमि प्रथमं तावत् काव्यं यत् अस्यैव प्रसंगस्य कृते मया प्रणीतं तत् काव्यं प्रस्तौमि तत् काव्यं प्रायः दृश्यते यत् मया एतत् दृश्यते समीचीनं दृश्यते पाषाणपूर्णं पुरं यथा वयं जानीमहे यत् अस्माकं देशस्य देशे यत् यः विषमविकासः सञ्जातः अस्ति ग्रामनगरयोर्मध्ये निर्धनधनिकयोर्मध्ये यावन् भेदः विषमविकासकारणात् सञ्जातमस्ति तस्य अस्यां महामार्यां तस्य दृश्यते तस्य भूयान् दोषः तदधिकृत्य अस्माकं निर्धनैः कथं श्रमिकैः कियान् कियत् कष्टं सोढं सह्यते निरन्तरम् अस्माभिः दृश्यते दृश्यश्रव्यमाध्यमैः तदेवाधिकृत्य मया एतत् काव्यं प्रणीतं तदहं प्रस्तौमि यस्य पुरस्य यस्य नगरस्य निर्माणार्थं तैः तथा प्रयतितमस्ति तत्रैव नगरे तेषां कृते वासः न लभ्यते भोजनं न लभ्यते किञ्चिदपि न लभ्यते अधुना तेषां यः ग्रामः अस्ति तत्रापि तैः गन्तुं न शक्यते तर्हि महती विपत्तिः तेषां शिरसि निपतिता वर्तते ये धनिकाः सन्ति ते तु लाक्डौन् मध्ये वर्तन्ते एव तेषां कष्टं न विद्यते कष्टं केषाम् अस्ति निर्धनानामेव अस्ति तदस्माभिः प्रस्तूयते अधुना सम्यक् एतद् दृश्येत इति कृत्वा स्क्रीन् शेयर् क्रियते दर्शकानां सर्वेषां समक्षं कविता स्याद् इति कृत्वा अधुना प्रारभे
यत्र त्वद्घटिता विभान्ति नगरे श्वट्टालिका मालिका, यत्र त्वद्घटिता विभान्ति नगरे श्वट्टालिका मालिका वस्तुं तत्र न ते दिना कोणोऽपि वास्तूयते। अत्र सम्बोध्यः वर्तते श्रमिकः। श्रमिकः कथ्यते यत्र नगरे अट्टालिका मालिका त्वया घटिता विभान्ति तत्रैव वासायते कतिचित् दिनानि वासाय कोणः अपि न गृह्यते, कोणः अपि न दीयते। अट्टालिका मालिका वस्तुं तत्र न ते दिनानि कतिचित् कोणोऽपि वास्तूयते। कृष्टैरन्न चयैस्तवैव भरिता कोष्ठा यदि अंशम् अस्यान् परंतु तव क्षुद्रेभ्यः अर्भकेभ्यः प्रसृतिः अपि मनाक् तत् ससेरिभर्भिः अन्नं तत् तव अर्भकेभ्यः न प्रसरति न उत्तिष्ठति। धन्यवादः। द्वितीयं पद्यमस्य उत्थानाय समर्पितस्तव निजो देहोऽपि येषां पुरे सम्प्रत्युद्धरणाय ते किल करस्तेषाम् अकिञ्चित् करः। धन्योऽस्मि। येषां उत्थानाय येषां विकासाय त्वया हे श्रमिक, हे निर्धन श्रमिक, त्वया निजः देहः निजं सर्वमपि सर्वस्वं समर्पितं पुरे नगरे सम्प्रत्युद्धरणाय ते किल करस्तेषां तेषां जनानां तेषां नागराणां जनानां तेषां नीतिनियन्त्रीणां जनानां करः ते उद्धरणाय तव सीदतः तव दुर्गतिपङ्के अवसीदतः तेषां करः अकिञ्चित् करः अस्ति, किञ्चिदपि न करोति तव कृते। कर्तुं स्वर्गसुचारुजीवितगतिं येषां त्वया रौरवास्सूढा सम्प्रति घस्मरां पिट्टहसे तेषां जुगुप्सा दृशम्। येषां जीवनं त्वया स्वर्गसुचारु कृतम् तत् कर्तुं तच्च कर्तुं रौरवाः नरकाः नरकानि सुधानि तदपि सम्प्रति तेषां जुगुप्सा दृशम्। तव कृते जुगुप्सायाः दृष्टिं ते घस्मरां घातुकां कुर्वन्ति तान् विषहसे सोढुमापतितं तव। विसर्ग विडम्बना स्वागत एक ऊपर बिंदी आधा वे आगे व्याहरत नेपथ्य कलकल ही वश्रुए थे आप नस्य पुरे माइक ऑफ कर दीजिए, सबके माइक ऑफ कर दीजिए। हाँ आपने अपने माइक ऑफ कर दीजिए। कलकल तो अच्छी बात है अगर सुनाई दे रहा है तो। शुक्ल जी आप पढ़िए। हाँ हाँ आप पढ़िए। हाँ डॉक्टर साहब, मैं ये सोच रहा था कि मेरी आवाज तो सुनाई पड़ रही है ना। जी जी नहीं नहीं पड़े, पढ़िए। बलराम जी की आवाज सुन रहा हूँ मैं। जी अच्छा, जी पढ़िए पढ़िए। तृतीयं पद्यं तावत् प्रस्तूयते। जी श्रमिकाणाम् अस्माकं देशस्य दुर्गति आपन्नानां दशाम् अधिकृत्य आपन्नस्य पुरे पुरस्तव करात् ग्रामोऽपि विभ्रश्यते। त्वं पुरम् आपन्नः पुरे आगतः परन्तु तव पुरः तव अक्ष्णोः पुरः एव ग्रामोऽपि विभ्रश्यते, तव हस्तात् ग्रामोऽपि नश्यति एव। हित्वा दैव तत्तत् पुरे आगतस्य तव ग्रामः अपि हस्तात् नश्यति तत् तथैव वर्तते यथा कश्चित् नैजमुडुपं सच्छिद्रनौ हित्वा दैव दरिद्रनैजमुडुपं सच्छिद्रनौ सेविता त्वया नगरं सेवमानेन त्वया वस्तुतः नैजम् उडुपं नैजम् प्लवं लघुं लघ्वीं नौकां
त्यक्त्वा सच्छिद्रानौः सेविता सच्छिद्रानौस्तावत् नगरमेव पुरा यत्पूः वर्तते याः सा छिद्रयुक्ता नौरिव वर्तते या कदापि त्वां गोडयिष्यत्येव हित्वा दैव दरिद्रनैजमुदुपं सच्छिद्रनौ सेविता आयातं सुखजीवनं मृगयितुं यस्यां नगर्यां त्वया दुर्दैवादिहितेन वापि सुलभो मृत्युः प्रतिष्ठायुतः यस्यां नगर्यां यस्मिन् नगरे महानगरेषु त्वं सुखजीवनं मृगयितुम् अन्वेष्टुमागतवान् परन्तु दुर्भाग्यमेतद् यत् तव मृत्युः अपि सप्रतिष्ठो मृत्युरपि न सुलभः अधुना बहुत सुंदर धन्योस्मि नो बंधुस्तरलांतरोत्र सरलः एषः वस्तुतः तव ग्रामः नास्ति परन्तु किं वर्तते पुरं वर्तते पाषाणपूर्णं पुरं अस्ति तो पत्थर की बनी हुई जिसमें पत्थर के लोग हैं ऐसे शहर हैं नो बंधुस्तरलांतरोत्र सरलः अत्र कश्चिदपि तव बंधुः नास्ति यस्य हृदयं तरलं स्यात् सरलश्च चापि स्यात् अत्र स्वामिनः वर्तन्ते सर्वे तव स्वामी खरो निष्ठुरः नो बंधुस्तरलांतरोत्र सरलः स्वामी खरो निष्ठुरः पाल्यो न त्वमिहासि वा करुणया अत्र तु त्वं लालनीयः पालनीयः वा नासि शोष्योऽसि सर्वे शोषकाः वर्तन्ते और त्वं च दासेरकः अस्ति असि दासोऽसि पाल्यो न त्वमिहासि वा करुणया शोष्योऽसि दासेरकः जानीहि क्षणतृष्णिका हतमते दूरापकृष्टैषते हे दूरापकृष्ट हे स्वकीयात् ग्रामात् दूरमपकृष्ट एतज्जानीहि क्षणतृष्णिका हतमते नो ग्रामः पर दुःख दुःखित इदं पाषाणपूर्णं पुरम् एतत् पाषाणपूर्णं पुरमस्ति तव ग्रामः नास्ति यत्र सर्वे परेषां दुःखेन दुःखिताः सन्तः दयन्ते सम्यक् उक्तम् सम्यक् सम्यक् साधुवादारा अन्तिमं पद्यमिदं अस्य कवितायाः अद्यत्वे श्रमिकाणां कृते किञ्चिदपि न विद्यते न ग्रामः अस्ति न नगरमस्ति न देशः अस्ति विश्वमपि न वर्तते विश्वमपि विश्वस्मिन्नपि विश्वे किञ्चिदपि स्थानं तथा नास्ति यत्र एते दुर्भाग्यहताः श्रमिकाः गच्छेयुः नो ग्रामः चिरहापितः तत्तु चिरमेव हापितः चिरमेव त्यक्तः ग्रामस्तव नास्ति अस्ति अपि चेत् दूरे वर्तते दूरं सुदूरे स्थितः नो ग्रामश्चिरहापितस्तव वशे दूरं सुदूरे स्थितः अथ च नगरमपि नास्ति नगरादेव तु एते उत्सर्यन्ते ग्रावीभूतमथो हितं न नगरं तुभ्यं चिराराधितम् तव यत् चिराराधितं नगरमस्ति चिरं यस्य आराधना त्वया कृता सेवा त्वया कृता तदपि अधुना ग्रावीभूतमस्ति तत् निष्पन्दम वर्तते निर्दयं सञ्जातमस्ति तव हितं तुभ्यं हितं न वर्तते ग्रावीभूतमतो मथो हितं न नगरं तुभ्यं चिराराधितं देशोऽपि न वर्तते तव नीचैर्नेत्रभिरञ्चितो हतबलो देशो न दिष्टायते ते दिष्टायते सौभाग्याय देशोऽपि न वर्तते तत्र किं कारणं नीचैः नेत्रभिः भ्रष्टैः दृष्टिरहितैः नेत्रभिः पूर्णः एषः हतबलः देशः तव दिष्टाय नास्ति नीचैर्नेत्रभिरञ्चितो हतबलो देशो न दिष्टायते अत एव एतत् सिध्यति यत् विश्वे विश्वगपीह हन्त शरणं शीर्णस्पृहाणां नवः युष्माकं शीर्णस्पृहाणां कृते विश्वक् सर्वत्र विश्वे अपि किञ्चिदपि शरणं न विद्यते नास्ति एतत् उत्तमम् अत्यन्तं निराशाजनकं पद्यं काव्यं वर्तते परन्तु एषा स्थितिः वर्तते एव अस्माकं वास्तविकी स्थितिः वर्तते डाक्टर् बलराम शुक्ल महोदय नितरां धन्योऽस्मि स्वभावोक्ति अलङ्कारेण उक्तं
नो ग्रामा नो ग्रामा पर दुखित इदं पाषाण पूर्णं पुरम पाषाण पूर्णं पुरम अहम् चिन्तयामि यत् समयः न वर्तते यदि समयः सेत्स्यति तदा कदाचित् श्रावयिष्यामः अधुना अन्यान् कवीन् शृणुमः अस्तु अस्तु धन्यवादाराम धन्यवादाराम अधुना अहम् धन्यवादान् ज्ञापयित्वा डॉक्टर बलराम शुक्ल महोदयानां वस्तुतः वदन्त्यपि यत् साहित्यं समाजस्य दर्पणः भवति हिंदी भाषायामपि वदन्ति साहित्य समाज का दर्पण होता है यत् समाजे भवति तत् सर्वं साहित्ये भवति तत् काव्ये भवति तु एतादृशः कवयः एव तत्र समाजस्य लोकस्य तर मर्मं जानन्ति पीडां जानन्ति स्थितिं जानन्ति तत्र प्रशासने तेषां स्वरं अग्रे सारयन्ति तो धन्यवाद आ रहा अधुना अहम निवेदे श्रीमंत आचार्य आचार्य पंकज मिश्र महाभाग अत्र उपस्थिता सन्ति ते प्रणम्यन्ते तत्र स्वागतम वर्तते अस्माकं